नमस्सर्वेभ्यः सुहृद्भ्यः गोभिर्विप्रैश्च वेदैश्च सतीभिः सत्यवादिभिः अलुब्धैर्दानशीलैश्च सप्तभिर्धार्यते भुवि इति श्लोकः संस्कृतसंसाधकसङ्घस्य सङ्घद्वारा उद्घोषितविषयः गृहे वस देशं रक्ष इति अस्मिन् विषयम् अधिकृत्य किञ्चित् वक्तुमिच्छामि. उपरि श्लोकः गोभिर्विप्रैश्च वेदैश्च सतीभिः सत्यवादिभिः अलुब्धैर्दानशीलैश्च सप्तभिर्धार्यते भुवि. अधुना सम्यक् रूपेण अस्य श्लोकस्य अन्वयः देशस्य कर्तुं शक्नुमः. यतोहि सर्वे अपि गृहे वसामः चेत् बहिः प्रदूषणं नश्यति एव न आयाति. पुनः गोसंरक्षण गृहे एव तिष्ठामः चेत् गोसंरक्षणं सम्यक् कर्तुं शक्नुमः. गोवध अत्यधिकम् इदानीं काले दृश्यते. अस्य निषेध बहिर्गमननिषेधकारणात् गोवधापि अधुना न दृश्यते खलु. अतः गोभिः अधुना भारतदेशः संरक्षितं भवति, संरक्षितो भवति. विप्रैश्च विप्राः एतावत्कालपर्यन्तं बहिः गत्वा बहिः अनुष्ठानं वा बहिः व्यवसायं वा उद्योगं वा कुर्वन्ति. अधुना गृहे एव तिष्ठन्तस्सन्तः सम्यक् रूपेण स्व इच्छानुसारेण स्वशक्त्यनुसारेण अपि किञ्चित् वा अधिकं वा अनुष्ठानं कर्तुं शक्नुवन्ति. तेषां विप्राणां द्विजानाम् अनुष्ठानेन तपश्चर्यया देशः रक्षणीयो भवति. वेदैश्च अनवर्थं गृहे एव तिष्ठ्वा स्थित्वा उषित्वा वेदाध्ययनं कुर्वन्ति एव. अधुना एव न सर्वदा अपि वेदाध्ययनः वेदाध्ययनः वेदपटवः ये वर्तन्ते ते सर्वेपि सर्वदा अपि स्वाध्ययनं कुर्वन्ति एव. तैः अस्माकं देशः रक्षणीयो भवति. अधुना इदानीं काले अत्यन्तम् आवश्यकं भवति वेदध्वनिः सर्वत्रापि. वेदध्वनिना प्रदूषणं दूरतः यास्यति इत्यपि अधुना शास्त्रज्ञाः भौतिकशास्त्रज्ञाः उच्यन्ते खलु, वदन्ति खलु. सतीभिः अर्थात् ये गृहे एव तिष्ठ्वा केवलं सेवनं कुर्वन्ति ताः एव सतीः न मम भावः. किन्तु अधुना बहिर्गमननिषेधकाले गृहे एव स्थित्वा श्वश्रोः यदि अयाचितः अर्थात् अतिथयः आगताः भवन्ति इदानीम् एतावत् पूर्वमेव आगन्ताः भवन्ति चेत् तेषां विषये परिचर्याः अर्थात् आतिथ्यं वा
पुनः किमपि कर्तुं शक्नुवन्ति इदानीं काले. पुनः दम्पत्योः विषये अपि परस्परम् अनुरागम् अभिवर्धते. बहिः गच्छन्ति, बहिः तेषां व्यवसायः यद्वर्तते, यः वर्तते, तं दृष्ट्वा तं व्यवसायं कर्तुं सर्वाः अपि बहिः गत्वा गृहम् आगत्य पुनः केवलं यन्त्ररूपेणैव तेषु कार्येषु निमग्नाः भवन्ति. किन्तु इदानीं काले विरामसमयः भवति, अवकाशदिनानि भवति, अतः सर्वैः अपि गृहे एव सर्वाः अपि गृहे स्थित्वा स्वपतिं परिचर्यया, स्वकुटुम्बस्य लालनपोषणया, सर्वदा अपि गृहरताः अर्थात् परस्पर अनुबन्धिनः, परस्परप्रेमानुबन्धिनः भवन्ति इदानीं काले. अतः तैः अपि रक्षणीयः भवति अस्माकं देशः. पुनः विषाणुः यो भवति तं विषाणुं दूरीकर्तुं तं विषाणुं दूरीकर्तुम् उत वा नाशनं कर्तुमपि अदृश्यरूपेण ये शक्ताः भवन्ति, गावः, विप्राः, वेदाः, सत्यः, ये सर्वे अपि सत्यवादिनः सर्वदापि सत्यमेव वदन्ति. अधुना एव न, सर्वदापि सत्यमेव वदन्ति. एवं प्रकारेणैव अदृश्यरूपेण अर्थात् अप्रकटितरूपेण ये शक्ताः तम् अणुं विषाणुं करोना विषाणुं दूरीकर्तुं शक्नुवन्ति, समर्थाः भवन्ति. अतः कदाचित् विषः अपि अमृततुल्यं भवति अस्माकं प्रति. अस्तु, नमो नमः.